अथ नमस्ते भगिनी। अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्त्वदीयवाच धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितो लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाया स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोऽपि दिष्टः समगात्कर्तममागतिप्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स्वपुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषित कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very good, Bhagini. Just two places. I just want to repeat, make sure I hear it properly. Second two, pada. Second sloka, pada two. द्रुहिणच्छाय भवस्त्वदीयवाचा Tadīya kadeva, bhavas tadīya vacha. Somewhere तदीयवाचा I heard it tadīya. तदीय I said तदीय Tadiya. Okay. I heard it Tadiya, something like that. But as long as you say Tadiya Vacha, that is good. Fifth, third. भवदीरितनारदोपदृष्टः Padishta. Okay, Bhagni. We said Naradopadishtaka, Naradopadishtaka. Very good. Dhanyavadam. नमस्ते भगिनी। Namaste. अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः
पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्री दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा वहरद्देवपथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very good, Bhumi. The third sloka, fourth one, I think you tried to say it correct by yourself. One more time say it. The third and fourth. The third sloka, fourth pada. वपुराविष्कुरुषे स्म कर्दमाय. Very good. Yeah, you had a little bit struggle in the beginning. Kurushe sma kartamaya. Yes. Yes. Dhanyavada. अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय
स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलञ्च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेव निरतायामत देवहूत्याम् कपिलस्त्वमजायता जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदौघात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Very good, Bhagwan. I didn't find any mistakes. I'll stop the recording.